ನಮಸ್ಕಾರ ನಾನು ನಾಗರತ್ನ ಎಂ ಎಸ್ ನಾನು ಭಾರತಿ ಮಂಜುನಾಥ್ ಶಾರದಾ ಕಲಾ ಕೇಂದ್ರ ಯೂಟ್ಯೂಬ್ ಚಾನೆಲ್ನಲ್ಲಿ ಇಂದು ಶಾರದಾ ದಾಸಿಯವರ ಹಾಡನ್ನು ಹಾಡ್ತಾಯಿದ್ದೀವಿ ಆನಂದ ದೇವಿ ಭವಾನಿ ಭುವನೇಶ್ವರಿ ತಾಯಿ ಜಗನ್ಮೋಹಿ भवानि भुवनेश्वरिताय जगन्मोहिनी जगदीश्वरी अम्ब परमेश्वरीताय जगदीश्वरि अम्ब परमेश्वरिताय परमपवने देवी शिव शङ्करिताय आनन्ददाय भवानि भुवनेश्वरि ताय जगन्मोहिनी अखिलाण्ड कोडि आदिपराशक्ति की आदि पराशक्ति कृपाकरी अखिलाण्ड कोडी की आदि पराशक्ति कृपाकरी आनन्दामृता वाी आनन्दामृता वाी अनन्तरूपिणि कामेश्वरी ताये आनन्ददायी देवी भवानी भुवनेश्वरी ताय सर्वजनाश्रिए शक्ति स्वूप संकटहारिणी सांब शंकरी सर्वजनाश्रये शक्तिस्वरूपिणि सङ्कटहारिणि साम्बशङ्करि शारददासि वेप ईश्वरी शारदासि विपेश्वरी सर्जन वन्दिते सर्वेश्वरिताय आ देवी, देवी भवानी भुवनेश्वरी ताये भुवनेशरीताय जगन्मोनी देवी भवानी भुवनेश्वरी ताये जगन्मोहिनी जगदीश्वरी अम्बा परमेश्वरी ताये जगदीश्वरी अम्बा पर परम पवन देवी शिव शंकर देवी भवानी भुवनेश्वरीताय जगन्मोहिनी भुवनेश्वरीताय जगन् मोहिनी भुवनेश्वरीताय जगन मोहिनी